ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र 46 पाठः गतपाठः प्रवृत्तः। तस्मिन् 46 पाठे वयं जरायाः जरसन्न्यतरस्यामिति सूत्रमादाय चिन्तनं कृतवन्तः। तत्र विशेषेण नाम जरा इत्यस्य शब्दस्य स्थाने अजादुविभक्तिपरतः जरस् इति आदेशः भवति इति अस्माभिः तत्र दृष्टमासीत्। तत्रैव तन्नाम यत्र तु हलादिविभक्तिः परतः भवति तत्र तु रामवदेव रूपाणि भवन्ति। यत्र अजादिविभक्तिः परतः भवति तत्र तु रामवत् रूपाणि अपि भवन्ति। अपि च जराशब्दस्य स्थाने जरस् इति आदेशोऽपि भवति इति अस्माभिः पठितम्। इति वस्तुतः अयं भागः तु विगतपाठे पठितः आसीत्। गतपाठे तु अस्य स्मरणं कृतम्। अपि च काशिकाकारस्य मतं पुरस्कृत्य कश्चन विमर्शः तत्र अस्माभिः कृतः। स च एवं यत् जरा इति शब्दस्य स्थाने जरसादेशः शास्त्रपरत्वं भजते। अपि च तृतीयाविभक्तेः एकवचने इनादेशः, पञ्चमीविभक्तेः एकवचने आदादेशः इत्यादयः आदेशाः शास्त्रपूर्वत्वं भजन्ते। तर्हि तत्र नाम काशिकाकारेण उक्तं यत् तत्र विप्रतिषेधम् आश्रित्य पूर्वविप्रतिषेधम् आश्रित्य तृतीयाविभक्तेः एकवचने, चतुर्थी तत्र पञ्चमीविभक्तेः च एकवचने तत्र आदौ जरसादेश एव नैव, आदौ इनादेशः एव विधेयः, अपि च आदादेश एव विधेयः। ततः परं तत्र जरसादेशः विधेयः। एवञ्च निरजरसिन निरजरसात् इत्यादीनि रूपाणि अपि भवन्ति इति तेन उक्तम्। अपि च षष्ठीविभक्तेः एकवचने अपि जरसादेशे सति निरजरस्य नैव, एवं तत्र जरसादेशः न भवति, तत्र निरजरस्य इत्येव भवति। अस्माभिः तु निर्जरः इति साधितं खलु पूर्वम्। इति काशिका कृता तत्र केषाञ्चन आचार्याणां मतानि उपस्थापितानि, नाम इति केचित् इति उक्तम्। इति कृत्वा केषाञ्चन अन्येषां मतानि तत्र उपस्थापितानि। परन्तु तत्र तत् भाष्यविरुद्धं भवति इति दीक्षितेन उक्तं। भाष्यविरुद्धं कथं भवति इति चेत् महाभाष्यकारेण तत्र टाङ्गसिंहस्वामिनाथस्याः इत्यनेन सूत्रेण इनादेशः न इति आदेशः एव वक्तव्यः इति उक्तम्। अपि च तेनैव सूत्रेण आदादेशः इति न वक्तव्यम्, अदादेशः इत्येव वक्तव्यम् इत्यपि उक्तम्। तर्हि भाष्यकारस्य वचनस्य सङ्गतिः कथं यदि निरजरसिन निरजरसात् इत्यादौ इकारस्य आकारस्य च श्रवणं स्यात्। नाम भाष्यकारेण लाघवदृष्ट्या आङिचापः इत्यत्रैव योगविभागः कर्तुं शक्यते। अनेन योगविभागेन एव तत्र नाम एतद् योगविभागं पुरस्कृत्य यदि इन इति अनुक्त्वा न इत्येव उच्यते, आत् इत्युक्त्वा
आत् इत्युक्त्वा अत् इत्येव उच्यते यदि तर्हि अपि अपेक्षितानि रूपाणि लब्धानि भवन्ति इत्युक्तम्। तर्हि तत्र यदि निरजरसिन निरजरसात् इत्यादीनि अपि रूपाणि भवन्ति तर्हि भाष्ये यः सिद्धान्तः चर्चितः नाम इनादेशः न कर्तव्यः इति या इष्टिः भाष्यकारस्य नास्ति, आदादेशः न कर्तव्यः, अदादेशः एव कर्तव्यः, इनादेशः इति न अपि तु न इति इत्येव आदेशः कर्तव्यः इति यदुक्तं तदर्थं सा असङ्गतिः स्यात्। एवं खलु? भाष्यस्य प्रतिपादितस्य सिद्धान्तस्य अत्र विरोधः स्यात्। अतः अन्येषां मतम् पुरस्कृत्य यद् उक्तं कौमुदी तत्र काशिकाकारेण तन्मतं न युज्यते इति एतावान् विषयः अस्माभिः गते पाठे प्रतिपादितः। अस्मिन्नेव विचारे यद्यपि वयं स्मः, तत्र गतपाठस्य अन्ते पङ्क्तिद्वयं यत् पठितं तदेकवारं पठामि। निर्जरसिन निरजरसादिति रूपसत्त्वे एतद्भाष्यासङ्गतिः स्पष्टैव। अत्र इकारस्य आकारस्य च श्रवणाय इनादेशे इकारोच्चारणावश्यकत्वात्। इकारोच्चारणम् अपि अपेक्षितं, तत्र आत् इत्यत्र च आ इत्यपि अपेक्षितं, तदपि अत्र योजनीयम्। एवं खलु? तस्मात् अत्र अनिष्टरूपत्वं लभ्येत वा न वा? अतः अनिष्टरूपत्वं नाम यदि एतत् प्रयोगद्वयम् अभविष्यत्यति तर्हि भाष्यकारः इनादेशे इकारस्य आवश्यकतां प्रकटयति स्म। आदादेशे च तत्र अत् इत्येव भवतु इति न कथयति स्म, आत् इत्येव भवतु इत्येव कथयति स्म। परन्तु भाष्यविरोधात् काशिकाकारेण अन्येषां यत् मतमत्र उत्प्रेक्षितं तत्तु न युज्यते इति तस्य खण्डनं क्रियते। अग्रे अस्मिन्नेव खण्डनक्रमे अग्रे अपि द्वित्राः पङ्क्तयः अत्र स्वमतपोषणाय, नाम निर्जरसिनः निरजरसात् इत्यादीनि रूपाणि न सर्वथा भवन्ति इति मतपोषणाय अग्रे काश्चन पङ्क्तयः इतोपि सन्ति उच्यमानाः। तत्र एतावान् विषयः अस्माभिः गते पाठे पठितः। अयम् अजन्तपुल्लिङ्गप्रकरणस्य 46 पाठः आसीत्। अधुना तावत् अजन्तपुल्लिङ्गप्रकरणस्यास्य 47 पाठः आरब्धः भवति। सः च एवं तत्र अग्रे इत्थं पङ्क्तिः वर्तते पठनीया। किञ्च गोनर्दीयस्त्वाः, गोनर्दीयः इति महर्षेः पतञ्जलेः नाम भवति। स्वस्य कृते स्वयं कथयति। तत्र महाभाष्यं यदि वयं पश्यामः तत्र दृश्यते। किञ्च गोनर्दीयस्तु आह, नाम गोनर्दीयस्तु आह नाम कथयति। किं कथयति? अतिजरैः इत्येव भवितव्यं, अतिजरैः इति अनेन एव रूपेण भवितव्यं। सन्निपातपरिभाषया इति जरायाः जरसन्न्यत्रसामिति सूत्रे भाष्ये स्थितं। अतिजरैः इत्येव भवितव्यं सन्निपातपरिभाषया, नाम इति रूप्रयोगः एव सन्निपातपरिभाषया अत्र भवितव्यः इति, नाम एतेन प्रयोगेण सन्निपातपरिभाषया अत्र भवितव्यम् इति। एवं खलु? तर्हि तत्र नाम अतिक्रान्तः जराम् इति अतिजरः, एवं खलु? अत्रापि तदेव भिस् प्रयोगः परतः भवति, तस्य ऐसादेशः भवति। ऐसादेशे सत्यपि तत्र अजातिपरकत्वे सत्यपि जरा इत्यस्य स्थाने जरसिति आदेशो न भवति। कुतः? तत्र
सन्निपातलक्षणः यः विधिः, सन्निपातः कः? अतिजर भिस् अनयोः संयोगेन अथवा सन्निपातेन एषः उत्पन्नः खलु। तर्हि सन्निपाते तत्र अकारान्तता अतिजर इति शब्दस्य या वर्तते, तत्र अन्ते विद्यमानस्य अकारस्य निमित्तं न भवति, तस्य विघातकस्य निमित्तं न भवति, एषः ऐस् इति कृत्वा तत्र अतिजरैः इत्येव रूपं भवति। कथयति इति जरायाः जरसन्निधर्मस्याम् इति सूत्रे भाष्ये स्थितं, नाम तस्मिन् सूत्रे भाष्ये एवं रीत्या भाष्यकारेण उक्तं वर्तते। सम्यक्। अग्रे निरजरसैः इति रूपाभ्युपगमे, नाम निरजरसैः इत्यपि रूपं भवति इति यदि स्यात्, तर्हि एतदसङ्गतिः, नाम एतस्य असङ्गतिः, एतस्य नाम भाष्ये कृतस्य अस्य विचारस्य असङ्गतिः स्पष्टा एव इति उच्यते। नाम तर्हि भाष्ये तु तत्र अतिजरैः इत्येव अङ्गीकृतं वर्तते। नाम तत्र अति इति वर्तते, अत्र तु निर् इति वर्तते। भेदः कः? जरशब्दस्तु समानः, एवं खलु। जराशब्दस्य स्थाने जरसादेशप्रसङ्गस्तु उभयत्रापि स्थानः समानः। तर्हि निरजरसैः इति यदि रूपं स्यात् तर्हि तु महाभाष्ये यदुक्तमिदं किम् अतिजरैः इत्येव भवितव्यम् इत्यस्य वचनस्य असङ्गतिः स्यात्। अग्रे कथयति अतः पूर्वविप्रतिषेधेन इत्यादि मतान्तरम् अशुद्धम् इत्यर्थः इत्युच्यते। नाम पूर्वप्रतिषेधेन तत्र आश्रित्य अन्येषां मतं यत् पुरस्क्रियते, उपस्थाप्यते काशिकाकारेण केचिदित्युक्त्वा, नाम यद्यपि तन्मतम् अन्येषां, परन्तु तथापि तद् भाष्यविरुद्धं, भाष्यविरुद्धत्वात् अस्माभिः नाङ्गीकर्तव्यम् इति। नाम तद् मतम् अन्यत् मतं, मतान्तरम् अन्यत् मतम् अशुद्धं वर्तते इति भावः। समीचीनम्। एतावान् विशेषः अस्मिन् जरायाः जरसन्निधर्मस्याम् इति सूत्रे अत्र भवति। समीचीनम्। अधुना तावत् अस्माभिः अग्रिमं सूत्रं पठनीयम्। एवञ्च निर्जर इति शब्दविषये कथं रूपाणि भवन्ति, तत्र रामशब्दवत्तरूपाणि तु भवन्त्येव, परन्तु अजादिविभक्तिः यदा परतः तदा तत्र जरसादेशयुक्तानि रूपाणि अपि भवन्ति इत्यपि विषयः अस्माभिः तत्र पठितः। समीचीनम्। ततः अग्रिमं सूत्रम् अत्र वर्तते। कथयति व्याख्याता, कथयति पश्यन्तु किम्। अथ पादशब्दस्य शसादौ विशेषं दर्शयितुमाह इति। पादशब्दः अकारान्तः वर्तते, पुल्लिङ्गे च व्यवह्रियते, प्रसिद्धः पुल्लिङ्गे प्रसिद्धव्यवहारापन्नः पाद इति शब्दः। तत्र सूत्रम् एवं भवति पद्दन्नोमासृन्निषसन् योषन् दोषन्यकञ्छकन्नुदन्नासन् छस्प्रभृतिषु इति वर्तते। एवं प्रकृतसूत्रे तत्र द्वे पदे भवतः प्रथमं पदं भवति पद्दन्नोमासृन्निषसन् योषन् दोषन्यकञ्छकन्। पुनः पठामि। पद्दन्नोमासृन्निषसन् योषन् दोषन्यकञ्छकन्नुदन्नासन्। पद इत्यतः आरभ्य आसन् एतावत् पर्यन्तम् एकं पदं भवति। सम्यक्। प्रथमाविभक्तौ इदं पदं भवति, एकवचनान्तं च भवति। शस्प्रभृतिषु इति द्वितीयं पदं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति।
तत्र व्याख्याता अपि कथयन्नस्ति, पश्यन्तु। पद दत् नस् मास् हृद् निश् असन् योषन् दोषन् यकन् शकन् उदन् आसन् एतेषां समाहारद्वन्द्वः भवति। अतः समाहारद्वन्द्वः अस्ति, अतः एकवचनं श्रूयते। अथवा प्रकारान्तरेण एवमपि विग्रहः वक्तुं शक्यते। पद् च दत् च नश्च माश्च हृत् च निश् च असन् च यूषन् च दोषन् च यकन् च शकन् च उदन् च आसन् च। पद्दन्नो मासन् नृषन् यूषन् दोषन् यकन् छुकन्नुदन्नासन्। समाहारद्वन्द्वसमासः इत्युक्तमेव। समाहारद्वन्द्वः वर्तते, अतः एव अत्र नपुंसकलिङ्गम् एकवचनं च वर्तते। सम्यक्। व्याख्याता अग्रे कथयति। आम्, शस् प्रभृतिषु इत्यस्य विग्रहं कुर्वन् वर्तते। नाम प्रथमस्य पदस्य तु विग्रहः कृतः, द्वितीयस्य पदस्य विग्रहं करोति। शस् प्रभृतिषु इति यद्मूले द्वितीयं पदमस्ति तस्य विग्रहं कथयति। शस् द्वितीया बहुवचनं, शस् अर्थात् द्वितीया बहुवचनं, सुऔजस् अमौट् शस्, एवं खलु। द्वितीया विभक्तेः बहुवचने किल भवति शस् इति। प्रभृतिः, प्रभृतिः अर्थात् आदिः। येषां, शस् प्रभृतिः येषां, ते शस् प्रभृतयः, तेषु शस् प्रभृतिषु इति सप्तमीविभक्तेः बहुवचनान्तमिदं रूपं शस्। तत्र बहुव्रीहिसमासः अत्र भवति, तदेव व्याख्यात्र उच्यमानमस्ति। शस् अर्थात् द्वितीया बहुवचनं, प्रभृतिः अर्थात् आदिः, येषां, येषाम् अर्थात् प्रत्ययविशेषाणां, ते शस् प्रभृतयः, तेषु शस् प्रभृतिषु कथयति। तद्गुणसंविज्ञानो बहुव्रीहिः। अत्र तद्गुणसंविज्ञानः बहुव्रीहिः वर्तते। यथा सर्वः आदिः येषां ते सर्वादयः, तानि तानि शब्दस्वरूपाणि सर्वादीनि इति तत्र यथा आसीत् किल, तद्वद् इहापि एवं खलु। अतः आम्, नाम शस् इत्यस्यापि अन्यपदार्थे अन्तर्भावः भवति। यथा तत्र सर्व इत्यस्यापि अन्यपदार्थे अन्तर्भावः भवति स्म, तद्वत् इति। सम्यक्। तर्हि अग्रे कथयति। अनुदात्तस्य चर्धुपदस्यान्यतरस्याम्, अनुदात्तस्य च ऋदुः पदस्यान्यतरस्याम् इत्यतः अन्यतरस्याम् इत्यनुवर्तते। तत् सूत्रम् अस्माभिः अग्रे पठिष्यते। अनुदात्तस्य चर्धुपदस्यान्यतरस्याम् इति, तस्मात् अन्यतरस्याम् इत्यनुवर्तते। अग्रे कथयति। शसादिषु परेषु पदादयः आदेशाः स्युः इत्यर्थः। एवं खलु। नाम एते आदेशाः परिगणिताः सन्ति सूत्रे। कति सन्ति पश्यन्तु। विग्रहः कृतः खलु स्वामि। पद् दत् नस् मास् हृद् निश् असन् यूषन् दोषन् यकन् शकन् उदन् आसन्, त्रयोदश सन्ति किल। पद् दत् नस् मास् हृद् निश् असन् यूषन् दोषन् यकन् शकन् उदन् आसन्, एवं त्रयोदश वर्तन्ते। सम्यक्। एते आदेशाः वर्तन्ते, केषाञ्चन स्थाने एते भवन्ति इत्यर्थः। सम्यक्। तर्हि अग्रे कथयति। किं कथयति पश्यन्तु। शसादिषु परेषु पदादय आदेशाः स्युरित्यर्थः इति। नाम शसादयः यदा परतः भवन्ति तदा एते पदादयः आदेशाः भवन्ति। शसादयः नाम तदेव शस् आदौ, शस् इति द्वितीया विभक्तेः बहुवचनं। सः शस् इति प्रत्ययः आदौ भवति येषां, तेषु केचन अथवा तेषु कश्चन यदि परतः भवति तदा एते आदेशाः भवन्ति। एतावता अस्माभिः आदेशानां विषये एव ज्ञातं वा न वा। एवं खलु। स्थानिनः के इति न ज्ञातमस्ति एतावता। नाम एते आदेशाः केषां स्थाने भवन्ति।
तर्हि तदुच्यते। नाम स्थानिनः के सन्ति अत्र तद् व्याख्यात्रादौ तत्र इङ्गितं क्रियते। कथयति पदाद्यादैः आदेशैश्च। नाम सूत्रे केवलाः पदादयः एते ये आदेशाः पठिताः, केवलाः एते आदेशाः ये पठिताः वर्तन्ते, तैः आदेशैः तत्र स्वानुरूपाः स्थानिनः आक्षिप्यन्ते इति। नाम तेषाम् अनुरूपाः ये स्थानिनः भवन्ति, किञ्चित् द्रष्टुं तत्सदृशाः, अर्थे अपि च समानाः ये वर्तन्ते, तादृशाः एव अत्र स्थानिनः अपि आक्षिप्यन्ते एतैः आदेशैः। एवं खलु? तर्हि अग्रे कथयति तदाह पदां पाददन्तेत्यादिना। मूले पश्यन्तु किमुक्तं। पाद दन्त नासिका मास हृदय निशा असृज यूष दोष यकृत् शकृत् उदक आस्य येषां पदादयः आदेशाः स्युः शसादौ वा इति। व्याख्यातारं पश्यन्तु किं कथयति। तदाह इत्युक्तं यथासङ्ख्यपरिभाषया पदादीनां क्रमेण पदादयः आदेशाः प्रत्येतव्याः इति। यथासङ्ख्यमनुदेशः समानः। एवं खलु? तर्हि सूत्रे तु पठिताः वर्तन्ते आदेशाः। सूत्रार्थे अस्मत्सौकर्यार्थं तत्र स्थानिनः पठिताः वर्तन्ते। सम्यक्। त्रयोदश अत्र आदेशाः वर्तन्ते, त्रयोदश एव च अत्र स्थानिनः वर्तन्ते। सम्यक्। अतः अत्र क्रमशः एते भविष्यन्ति। यथा प्रथमः आदेशः कः अस्ति सूत्रे पद्, सः कस्य स्थाने भविष्यति? पादस्थाने। नाम पादस्य स्थाने पद इति आदेशः भविष्यति। दन्तस्थाने दत्, नासिकास्थाने नस्। एवं खलु? मासस्थाने मास् इति सकारान्तः, हृदयस्थाने हृद् दकारान्तः, निशा इति आकारान्तस्य स्थाने निश् इति शकारान्तः, असृज इत्यस्य जकारान्तस्य स्थाने असन् इति नकारान्तः आदेशः, यूष इत्यस्य अकारान्तस्य स्थाने यूषन् इति आदेशः। एवं खलु? दोष इत्यस्य स्थाने दोषन् इति आदेशः। एवं खलु? यकृत् इत्यस्य स्थाने यकन् इति आदेशः, शकृत् इत्यस्य स्थाने शकन् इति आदेशः, उदक इत्यस्य स्थाने उदन् इति आदेशः। एवं खलु? आस्य इत्यस्य स्थाने आसन् इति आदेशः च भवति इति भावः। येषां पदादयः आदेशाः स्युः शसादौ वा। शसादौ विभक्तौ तु परतः विकल्पेन भवन्ति एते आदेशाः इत्यर्थः। शसादु परतः विकल्पेन भवन्ति एते तावदेव। शसादिविभक्तिस्तु परतः अपेक्षिता एव। अतः पश्यन्तु, सूत्रे आदेशाः उक्ताः, ये स्थानिनः सङ्कलिताः सूत्रार्थे ते तत्सदृशाः एव दृश्यन्ते। यथा प्रथममेव पश्यन्तु, पद इति आदेशः वर्तते सूत्रे पठितः। तर्हि स्थानिकः तदनुरूपः पाद इत्येव अत्र स्थानि गृह्यते। समीचीनम्। एवञ्च एतच्च व्याख्यानात् अत्र लभ्यन्ते। नाम सूत्रकारेण केवलाः तत्र आदेशाः एव परिगणिताः, स्थानिनस्तु न परिगणिताः। तर्हि स्थानिनः कुतः आनयाः? तान् स्थानिनः उत्तरवर्तिनः ऋषयः, महाभाष्यकारो वा अथवा तदुत्तरवर्तिनः तत्र व्याख्यातारः, अष्टाध्याय्याः व्याख्यातारः, ते प्रयोगान् दृष्ट्वा कल्पयन्ति। नाम यस्मिन् प्रयोगे तत्र पदादेशः दृश्यते, अर्थस्तु पाद इत्यस्य तत्र दृश्यमानः वर्तते, तर्हि तैः
ततः सूत्रकारस्यापि अनुशासनं अवलोक्यते। अर्थात् पद्दन्नोमासीति ते पश्यन्ति, तथा तत्र तन्नाम एवम् अर्थसाम्यं प्रयोगञ्च दृष्ट्वा आदेशाः उत्तरवर्तिभिः आचार्यैः अस्माकं कृते सौकर्येण प्रदत्ताः। अत्र नैव स्थानिनः आदेशास्तु सूत्रे वर्तन्ते एव, स्थानिनः अर्थसाम्यमादाय प्रयोगाञ्च दृष्ट्वा अस्माकं कृते उत्तरवर्तिभिः आचार्यैः इदं प्रदत्तं, नाम सज्जीकृत्य सौकर्येण अस्माकं कृते दापितम्। अस्माकं पुरतः तु सूत्रार्थः वर्तते, सरलः वर्तते, क्लेशः एव नास्ति। तत्र क्रमशः ये स्थानिनः सूत्रार्थे परिगणिताः तेषां तस्य स्थानिनः स्थाने सः सूत्रे पठितः तत्तत्सङ्ख्यापन्नः सः पठितः आदेशः अस्माभिः विधेयः वर्तते इति। समीचीनम्। इति तु सूत्रार्थः। अग्रे अत्र उच्यते ग्रन्थकारेण, व्याख्याता तत्र इङ्गितं करोति तत्प्रामादिकमिति इति। तत्प्रामादिकम् मूले पश्यन्तु किं प्रामादिकम् इति किम् उच्यमानं वर्तते खलु, कस्य खण्डनं क्रियमाणम् अस्ति इति चेत् पश्यन्तु यत्तु आसनशब्दस्य आसन्नादेशः, एवं खलु। तत्र असन् इति आदेशः कस्य स्थाने विहितः? नैव, आसन् इति नकारान्तः आदेशः कस्य स्थाने विहितः सूत्रे? आसन् इति आदेशेषु अन्तिमः वर्तते, विग्रहवेलायां दृष्टं खलु। सः कस्य स्थाने विहितः? अर्थात् सूत्रार्थे कः अन्तिमः स्थानी? आस्य। कः वर्तते? आस्य इति स्थानी अन्तिमः वर्तते। तस्य आस्य इति शब्दस्य स्थाने आसन् इति आदेशो विधीयते, एवं खलु। तर्हि तत्र नैव तत्र आसन् इत्यस्य शब्दस्य स्थाने नैव, आस्य इति शब्दस्य स्थाने आसन् इति आदेशः विधीयते। यतः सूत्रे आदेशेषु अन्तिमः आसन्, सूत्रार्थे स्थानेषु अन्तिमः आस्य। तर्हि आस्य शब्दस्य स्थाने आसन् इति आदेशः विधीयते इति स्पष्टता अस्माकम् अस्ति। आसन् इति च नकारान्तः शब्दः, नकारान्तः आदेशः। सम्यक्। तत्र मूले पश्यन्तु यत्तु आसनशब्दस्य आसन्नादेशः, एवं खलु। तदनुरूपाः अत्र स्थानिनः स्वीक्रियन्ते इत्युक्तं खलु। अतः केचन कथयन्ति आसन् इति आदेशः तत्र आसन इति शब्दः वर्तते खलु, आसधातोः ल्युडन्तः, ल्युटः तत्र यु इति यः भवति तस्य स्थाने अनादेशः क्रियते, तस्य अन इति अवशिष्यते, एवं खलु। आसन् इत्यस्य स्थाने नाम आसन इति अकारान्तः यः शब्दः वर्तते तस्य स्थाने आसन् इति आदेशः भवति, नकारान्तः आदेशः भवति इति केचन कथयन्ति। कः कथयन्ति? काशिकाकारः कथयति। इति काशिकायां यदुक्तं तदेव कथयति। नाम आसनशब्दस्य आसन्नादेशः, नाम आसन् इति अकारान्तस्य स्थाने आसन् इति आदेशः इति काशिकायाम् उक्तं तत् प्रामादिकम्। तथा न भवति। आस्य शब्दस्य स्थाने एव आसन् इति आदेशः, न तु आसन इति अकारान्तस्य स्थाने आसन् इति आदेशः। यद्यपि उभयोः किञ्चित् रूपे साम्यता अपि दृश्यते, एकत्र हलवर्णः एव नास्ति अन्ते, क्षन्तव्यः अन्ते अकारवर्णः एव नास्ति एकत्र अन्ते, अन्यत् सर्वं समानम् अस्ति। अतः आसन इति अकारान्तः यः शब्दः
तस्य स्थाने आसन् इति अयं नकारान्तः आदेशः भवति इति सत्यं। तत्र रूपसाम्यं यद्यपि भासते, एवं खलु, परन्तु तत्र नाम एवं नास्ति। आस्य इति मुखार्थे यः शब्दः प्रयुज्यते, आस्य इत्यस्य स्थाने अयम् आसन् इति आदेशः वर्तते। काशिकायां तु यदुक्तं तत् प्रामादिकम् अस्ति, तत्तेन प्रमादः कृतः सम्यक्तया तत्र न विचारितं। कथयति भ्रममूलकमित्यर्थः, नाम सः भ्रमे पतितः। तेन दृष्टम् आसन इति शब्दः अकारान्तः आसन्वद् दृश्यते, अतः सः आसन् इति अकारान्तं शब्दम् अत्र स्थानिनं स्वीकृतवान्। आसन् इति आदेशं नकारान्तं तस्य स्थाने सः प्रतिपादितवान्। तथा नास्ति। कुतः कथयति अग्रे, हव्या जुह्वान आसनि इति मन्त्रे आसन्यं प्राणमूचुः इत्यादौ च आस्यार्थकत्वस्य एव दर्शनादिति भावः। हव्या जुह्वान आसनि, आसनि अर्थात् मुखे आस्ये इति तत्र अस्मिन् मन्त्रांशे आसनि इत्यस्य तत्र प्रसङ्गवशात् व्याख्यावशात् च मुखार्थः एव तत्र दृश्यते। मुखं च आस्य इत्यस्य, मुखस्य च पर्यायशब्दः आस्य भवति, न तु आसन इति भवति। अपि च आसन्यं प्राणमूचुः, आसन्यं, तत्रापि आसन् इति शब्दात् यत् प्रत्ययः तद्धितः, यत् प्रत्ययः कश्चन विहितः वर्तते, तस्मात् आसन्यम् इति प्रयुक्तं वर्तते। तत्रापि मूलतः शब्दः आसन् इति एव प्रयुक्तः, ततः एव यत् प्रत्यये सति आसन्य आसन्य आसन्यम् इति यदि तद्धितप्रत्ययान्तमिदं तर्हि आसन्यं प्राणमूचुः इत्यादौ च, नाम एतादृशेषु च प्रयोगेषु आस्यार्थकत्वस्यैव, नाम आस्यार्थकः एव आसन् शब्दः प्रयुक्तः दृश्यते। आस्यार्थकत्वस्यैव दर्शनादिति भावः, नाम आस्यार्थकत्वस्यैव दर्शनात्, नाम वेदे वा अथवा एतत् द्वितीयः यः प्रयोगः आसन्यं प्राणमूचुः इत्यादिषु प्रयोगेषु च तत्र मुखार्थस्य एव आसनशब्दस्य अथवा आस्यार्थस्य एव आसनशब्दस्य प्रयोगः अभीष्टः वर्तते, खलु। यदि आसन इत्यस्य स्थाने आसन् इति आदेशः अभविष्यत् तर्हि प्रकृते वेदमन्त्रेषु कथं वा आसन् इत्यस्य मुखार्थः ग्राह्यः, कथं वा तत्र वयं तर्हि तत्रापि अस्माभिदमेव वक्तव्यं स्यात्। वेदमन्त्रस्य भागः दर्शितः खलु, हव्या जुह्वान आसनि अथवा आसन्यं प्राणमूचुः इत्यत्रापि अस्माभिः तत्र इदमेव वक्तव्यं स्यात् यत् तत्र आसन इति यस्य उपरि उपविशन्ति वयं उपविशामः वयं, तादृश आसन् इति अकारान्तस्य शब्दस्य स्थाने अत्र आसन् इति आदेशः जातः वर्तते। तथा चेत् तत्र अनिष्टार्थः भवति, अर्थसङ्गतिरेव न भवति वेदेषु येषु स्थलेषु। अतः तत्र काशिकायाम् आसन इत्यस्य शब्दस्य स्थाने, नाम अकारान्तः आसन इति यः शब्दः तस्य स्थाने आसन् इति नकारान्तः आदेशः तु प्रामादिकः वर्तते इति भावः। समीचीनम्। तर्हि आस्य इत्यस्य शब्दस्य स्थाने एव आसन् इति आदेशः नकारान्तः विवक्षितः वर्तते सूत्रकारस्य, न तु आसन इति अकारान्तस्य स्थाने अयम् आसन् इति आदेशः वर्तते इति तु न भ्रमितव्यम् इति उक्तम्। आम्, काशिकाकारस्यापि अत्र युक्तयः भवितुम् अर्हन्ति, एवं खलु। अतः एकवारं काशिकाकारः किं पश्यति, किं तत्र प्रतिपादयति, अथवा तद्व्याख्यातारः व्याख्यातारौ यौ वर्तेते, तत्र अस्माकं पदमञ्जरीकारः हरदत्तः, न्यासकारः च जिनेन्द्रबुद्धिः,
तयोः अपि एकवारम् अभिमतम् अस्मिन् विषये द्रष्टव्यं भवेत्। समीचीनम्। अग्रे उच्यते ततः दन्तशब्दस्य सुटिरामवत् इति। पद्दन् तर्हि तत्र दन्तशब्दस्तु अग्रे चर्चयिष्यते, परन्तु ततः पूर्वं पादशब्दस्य रूपाणि साधनीयानि खलु। मूले पश्यन्तु, पादः पादौ पादाः पादम्, तानि तु अस्माभिः साधनीयं। व्याख्याता तु अग्रिमविचारं प्रति प्रविष्टः इतः कुतः दन्तशब्दस्य सुटिरामवत्। तद् अग्रेव द्रक्ष्यामः। पादन् नाम द्वितीयस्य आदेशस्य विषये तेन चर्चा आरब्धा वर्तते। पादशब्दविषये तु यानि रूपाणि मूले दत्तानि सन्ति तानि अस्माभिरेव तत्र साधनीयानि वर्तन्ते। सम्यक्। तर्हि मूले पश्यन्तु किम् उक्तम्। पादः पादौ पादाः, पादं शसादौ विभक्तिषु परतः इत्येव उक्तं खलु। अतः तत्र तदेव पाद इति अकारान्तस्य स्थाने, नाम पाद इति अकारान्तशब्दः वर्तते, तस्य प्रथमा विभक्तिः पादः पादौ पादाः इत्येव। द्वितीयाविभक्तेः एकवचने पादं, द्विवचने पादौ। तदेव कथयन्नस्ति, पादः पादौ पादाः नाम प्रथमाविभक्ति, पादं पादौ अर्थात् द्वितीयाविभक्तेः एकवचनं बहुवचनं च। शसः आरभ्य कथयति, पदः पादाम्, एवं खलु। नाम तत्र पाद इत्यस्य स्थाने पद इति आदेशः भवति दकारान्तः। क्व द्वितीया बहुवचने, अतः पादान् मूले पश्यन्तु, पदः इत्यपि रूपं दत्तं, पादान् इत्यपि रूपं दत्तं, रूपद्वयमत्र द्वितीया बहुवचने भविष्यति। यतः सूत्रे उक्तं तत्र अन्यतरस्याम् इति अनुवृत्य विकल्पेन भवति इति उक्तं खलु। पदादयः आदेशाः स्युः शसादौ वा इत्युक्तं, नाम विकल्पेन एते आदेशाः भवन्ति इत्यर्थः। सम्यक्। अतः यत्र तु रामवत् रूपं, यत्र तु पादशब्दः अकारान्तः तत्र तु रामवत् रूपाणि भविष्यन्ति। अतः बहुवचने अपि पादान् रामान् इतिवत्। परन्तु शसविभक्तेः आरभ्य तत्र विकल्पेन पदादयः एते आदेशाः भवन्ति खलु। अतः पाद इत्यस्य शब्दस्य स्थाने पद इति आदेशः शस् परतः भवति। अतः पद शस्, पद अस् इत्यवस्थायां पदस् सस्य ऋत्विसर्गे सति पदः इत्यपि रूपं भवति द्वितीयाविभक्तेः बहुवचने। सम्यक्। अग्रे उक्तं पदा पादेन इत्यादि, एवं खलु। एवमेव अन्यानि अपि रूपाणि अत्र अस्माभिः ज्ञातव्यानि। तृतीयाविभक्तेः एकवचने, इदानीं सर्वत्रापि आन्तं यावत् सप्तमी बहुवचनान्तं वचनान्ताः शब्दाः अत्र विकल्पेन पदादेशं प्राप्स्यन्ति, एवं खलु। एकत्र तु रामवदेव रूपाणि भविष्यन्ति, पादेन पादाभ्यां पादैः इति स्पष्टमेव अस्ति। पदादेशपक्षे तु पदापद्भ्यां पद्भिः, चतुर्थी पदे पद्भ्यां पद्भ्यः, पञ्चमी पदः पद्भ्यां पद्भ्यः, षष्ठी पदः पदोः पदां, सप्तमी पदिपदोः पत्सु, खलु। पदिपदोः पत्सु इति तत्र सप्तम्यां रूपाणि भविष्यन्ति। आम्, अकारान्तपुल्लिङ्गपक्षे तु रामशब्दवदेव सर्वाणि रूपाणि भविष्यन्ति, खलु। तृतीया विभक्तेः एकवचने पादेन, ततः अग्रे पादाय, पादात्, पादस्य, पादेषु, एवं रीत्या तानि अग्रिमानि रूपाणि तत्र अस्माभिः बोधनीयानि, अग्रिमाणि। समीचीनम्। अतः पद्दन्नोमास, पद अर्थात् पादशब्दस्य पद इति आदेशः भवति यः, तस्य विषये एतावता
वयं तत्र पठितवन्तः। समीचीनं। ततः परं द्वितीयः आदेशः अस्माभिः द्रष्टव्यः। सूत्रे द्वितीयः आदेशः कः? दन् इति आदेशः। पद् इति प्रथमः आदेशः, दन् इति द्वितीयः आदेशः। ततः अग्रे कथयति, दन्तशब्दस्य सुटिरामवत्। दन्तशब्दस्य स्थाने खलु दन् इति आदेशः भवति इति वयं जानीमः। तर्हि उच्यते सुटिरामवत्। सुट् नाम सुट् अत्र प्रत्याहारः। सर्वनाम्नः आमि सर्वनाम्नः सुट्, सः सुट् न, परन्तु सु औ जस् अम् औट् अर्थात् सु इत्यस्य सु इत्यतः आरभ्य अम् औट् द्वितीयाविभक्तेः द्विवचनस्थः यः प्रत्ययः अथवा द्विवचने भवति यः प्रत्ययः, तं प्रत्ययं यावत् तत्र सुट् इति तत्र प्रत्याहाराः भवन्ति। अर्थात् पञ्च क्षन्तव्यः, सुट् इति प्रत्याहारः भवति, पञ्च तत्र प्रत्ययाः भवन्ति इत्यर्थः। समीचीनं। दन्तशब्दस्य सुटिरामवत् इत्युक्तं नाम रामः रामौ, रामः रामं, रामौ एवं रीत्या यथा रूपाणि तद्वत् अत्रापि दन्तः दन्तौ, दन्ताः दन्तं दन्तौ एवं रीत्या रूपाणि भवन्ति इति भावः। सम्यक्। अग्रे उच्यते श्यसि पद्दन् इति दत् आदेशः इति। शसि परतः, यतः शस्प्रभृतिषु इत्युक्तं खलु। शसादयः यदा परतः भवति अत्र निमित्तसप्तमी सा शस्प्रभृतिषु नाम एते शसादयः यदा परतः भवन्ति तदा इति भावः। समीचीनम्। अतः तत्र उक्तं शसि पद्दन् इति दत् आदेशः। पद्दन्नो मासन्नषसन् योषन् दोषन् यकिञ्चकन्नुदन्नासन् शस्प्रभृतिषु इत्यनेन सूत्रेण दन्त इत्यस्य शब्दस्य स्थाने दत् इति आदेशः। सम्यक्। ततः दत् अस् शस् अस्ति खलु वर्थः, शसः किमवशिष्यते? अस्। सम्यक् अवधानं कर्तव्यम् अत्र। एतस्य एकस्य प्रयोगस्य व्याजेन महती व्यवस्था काचित् अग्रे, अपि च अतीव मुख्या व्यवस्था च अग्रे अस्माभिः द्वित्रैः सूत्रैः पठिष्यते। अतः अवधानं कुर्वन्तु। यद्यपि सर्वत्रापि भवन्तः अवधानं कुर्वन्ति, परन्तु अत्र विशेषेण किञ्चित् बुद्धिं कुर्वन्तु। यतः समग्रे शास्त्रे, समग्रायाम् अष्टाध्याय्याम् अग्रे प्रायशः सर्वस्मिन्नपि प्रकरणे, प्रायशः इति वदामि, केषुचित् प्रकरणेषु नापि स्यात्, परन्तु बाहुल्येन आधिक्येन अग्रिम द्वित्राणि सूत्राणि यानि अचिरेण अस्माभिः अधुना पठिष्यन्ते, तत्र यचिभं स्वादिष्व सर्वनामस्थाने सुडनपुंसकस्य इत्यादीनि, तेषां सम्बन्धः अग्रे महान् भूयान् वर्तते। अस्तु, तर्हि किं कथयति? दत् अस् एवं खलु। दन्त इत्यस्य शब्दस्य स्थाने दत् इति आदेशः कृतः वर्तते। ततः तत्र शस् प्रत्ययः परतः तस्य अस् इति अवशिष्यते। दत् अस् इति स्थिते तकारस्य खलु, नाम दत् इत्यत्र विद्यमानः यः तकारः तस्य झलान् जषोन्ते इति पदान्ते विधीयमानजष्टुम् आशङ्कितुं पदसंज्ञाविधायकं सूत्रं वक्ष्यति। एवं खलु, नाम दत् अस् इति स्थितिः। दत् इति पद्दन्नमास् इत्यनेन आदेशः कृतः वर्तते। अयञ्च आदेशः तकारान्तः वर्तते इति स्मर्तव्यं। सम्यक्। प्रथमः आदेशः पद् इति तु दकारान्तः, द्वितीयः एषः आदेशः दत् इति तकारान्तः। सम्यक्। तदुच्यते तदेव दत् अस् इति स्थिते तकारस्य, नाम तकारः यः वर्तते खलु, तस्य झलाञ्जषोन्त् इति पदान्ते विद्यमानजष्त्वम् आशङ्कितुं, झलाञ्जषोन्त् इत्यनेन पदस्य अन्ते विद्यमानानां झलवर्णानां स्थाने अथवा पदस्य अन्ते विद्यमानस्य झल् वर्णस्य स्थाने जश् इति आदेशः भवति
इति खलु पठितम् अस्माभिः। तर्हि तेन प्रकृते दत् शस् दत् अस् इत्यवस्थायामपि दत् इत्यत्र यः तकारः तस्य तकारस्य तत्र जष्ट्वं भवेत् इति तत्र आशङ्क्यते आदौ। तदेव कथयति पदान्ते विधीयमानजष्ट्वम् आशङ्कितुं जष्ट्वं भवेत्। जष्ट्वं च कथं भवेत् तस्य न जष्ट्वस्य आशङ्का अपि कथं स्यात्, तस्य पदत्वं खलु आदौ स्यात्। यस्य अन्ते सः झल्वर्णः वर्तते, यस्य झलः स्थाने झलान् जषोन्ति इत्यनेन जश्वर्णः कर्तव्यः वर्तते। एवं खलु कथयति पदान्ते विधीयमानजष्ट्वम् आशङ्कितुं पदसंज्ञाविधायकं सूत्रं वक्ष्यति। अग्रे वक्ष्यति किं स्वादिष्व सर्वनामस्थाने इति अत्रैव वक्ष्यति, अग्रे अचिरेण वक्ष्यति ग्रन्थकारः। नाम तत्र दत् शस् इत्यवस्थायां दत् इत्यस्य सुबन्तत्वं नास्ति चेदपि पदसंज्ञा भवति अथवा प्राप्नोति। परन्तु केन भवति सा पदसंज्ञा तद् अग्रे स्वादिष्व सर्वनामस्थाने इति वक्ष्यति। तस्मिन् स्वादिष्व सर्वनामस्थाने यत् सूत्रं पठनीयं तत्र किं सर्वनामस्थानम् इति आदौ खलु ज्ञातव्यं। सर्वनामस्थानं नाम किम् इत्यतः आह। तर्हि परस्परं सम्बन्धः अस्ति अत्र पश्यन्तु। दत् शस् इत्यत्र दत् इत्यत्र झलां जषोन्ते इत्यनेन जष्ट्वं प्राप्तं भवति इत्युच्यते। परन्तु जष्ट्वं कथं प्राप्तं भवति तदर्थं तु पदस्य अन्ते खलु झलवर्णः अपेक्षितः। तर्हि तत्र प्रतिपादयिष्यते यत् दत् शस् इत्यवस्थायां दत् इत्यत्र यः तकारः सः पदस्य अन्ते कथं भवति इति प्रतिपादयिष्यते। एवं खलु। परन्तु तस्य पदत्वं केन प्रतिपादयिष्यते अथवा केन वक्ष्यते स्वादिष्व सर्वनामस्थाने इत्यनेन वक्ष्यते। तस्मिन्नपि सूत्रे सर्वनामस्थानं नाम किम् इति वक्ष्यते। एवं खलु। तस्मिन्नपि सूत्रे सर्वनामस्थानं नाम किम् इति अग्रे वक्ष्यते। परन्तु तदेव सर्वनामस्थानं नाम किं तद् अधुना अग्रिमेण सूत्रेण उच्यमानं वर्तते। अतः एतावत्पर्यन्तं ये विचाराः कृताः नाम कथं अत्र जष्ट्वस्य आशङ्का क्रियते, परन्तु केन क्रियते झलां जषोन्ते इत्यनेन सूत्रेण क्रियते। परन्तु झलां जषोन्ते इत्यनेन सूत्रेण जष्ट्वम् अत्र आशङ्कनीयं यदि तर्हि प्रकृते तत्र पदत्वं सम्पादनीयं खलु भविष्यति। तदा एव तस्य आशङ्का अपि कर्तुं शक्यते। दत् इत्यस्य पदत्वं सम्पादनीयं भविष्यति। तच्च स्वादिष्व सर्वनामस्थाने इत्यनेन प्रतिपादयिष्यते। तर्हि तत्र सर्वनामस्थानं नाम किम् इति उच्यते। इत्यतः आह कथयति किं कथयति पश्यन्तु। सुडनपुंसकस्य इति एवं खलु। तत्र सूत्रम् इदं द्विपदात्मकं भवति। सुट् इति एकं पदं भवति, अनपुंसकस्य इति द्वितीयं पदं भवति। तत्र सुट् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। एवं खलु। न नपुंसकम् अनपुंसकं तस्य अनपुंसकस्य एवं तत्र उच्यते। एवं खलु। नञ् तत्पुरुषसमासो भवति। सुट् इति प्रथमान्तं भवति इत्युक्तमेव। तत्र कथयति व्याख्याता शिसर्वनामस्थानम् इत्यतः सर्वनामस्थानम् इत्यनुवर्तते। अष्टाध्याय्यां तदेव प्रथमाध्यायस्य प्रथमपादस्य 43 सूत्रं भवति सुडनपुंसकस्य। तत्र शिसर्वनामस्थानम् इत्यस्मात् सूत्रात् सर्वनामस्थानम् इत्यनुवर्तते। सम्यक्। शि इत्यपि एकं सर्वनामस्थानं भवति, परन्तु तदेव न, अन्येपि सर्वनामस्थानसंज्ञकाः वर्तन्ते। तच्च एतेन सूत्रेण ज्ञास्यते। अग्रे कथयति अक्लीबम्। तत्र
तत्र नाम अक्लीबं नपुंसकभिन्नप्रातिपदिकम् अक्लीबम् इत्यनेन किं ज्ञेयं नपुंसकभिन्नप्रातिपदिकम् इति सूत्रार्थे वक्ष्यते अग्रे तस्य सुटु सर्वनामस्थानसंज्ञं स्यादित्यर्थः नाम सूत्रस्य अर्थं सामान्यतया कथन्यस्ति आदौ सामान्येन वा विशेषेण वा अयमेव सूत्रार्थः परन्तु सूत्रार्थं कृतवान् मूले ग्रन्थकारः यतः तं प्रति प्रापयन्नस्ति अस्मान् व्याख्याता एवं खलु तस्य सुटु तस्य कस्य अक्लीबस्य नाम अनपुंसकस्य नाम नपुंसकलिङ्गेन भवति यत् प्रातिपदिकं तस्मात् विहितः यः सुट् तस्य सुट् तस्मात् विहितश्चेदपि तत्सम्बद्ध एव खलु सः सुट् अतः तस्य इति षष्ठी उच्यते सम्यक् अतएव सूत्रे अनपुंसकस्य इत्यपि उक्तम् नाम नपुंसकलिङ्गे विद्यमानात् शब्दात् विहितः यः सुट् सः न नपुंसकलिङ्गभिन्नलिङ्गशब्दात् विहितः यः सुट् सः सुट् नाम स्त्रीलिङ्गशब्दात् अथवा पुल्लिङ्गशब्दाच्च विहितः यः सुट् सः अत्र गृह्यते न तु नपुंसकलिङ्गशब्दात् समीचीनम् तस्य सुट् सर्वनामस्थानसंज्ञं स्यादित्यर्थः नाम सर्वनामस्थानसंज्ञं भवति तस्य सर्वनामस्थानसंज्ञा भवति पुल्लिङ्गे अथवा स्त्रीलिङ्गे विद्यमानं यत् प्रातिपदिकं तस्मात् प्रातिपदिकात् विहिताः तत्र सु औजस् अम् औट् इति पञ्चप्रत्ययाः एतेषां सर्वनामस्थानसंज्ञा भवति नपुंसकलिङ्गात् विहितानां तु न भवति इति स्मर्तव्यम् अग्रे महती अपेक्षा भविष्यति विशिष्य अजन्तनपुंसकलिङ्गेषु वा हलन्तेषु वा नपुंसकलिङ्गप्रकरणेषु समीचीनम् कथयति तत्र सुट् शब्दम् अप्रसिद्धार्थत्वाद्व्याचष्टे सुट् शब्दः यः वर्तते सः तथा प्रसिद्धिं न वहति अतः कथयति सुट् शब्दम् अप्रसिद्धार्थत्वात् नाम तस्य तथा प्रसिद्धिर्न वर्तते इति कृत्वा व्याचष्टे तस्य व्याख्यानं करोति तद्व्याख्याति इति भावः मूले मूलकारः किं कथं व्याख्याति किञ्च कथयति सुडिति प्रत्याहारः उक्तं खलु मूले पश्यन्तु सुडिति प्रत्याहारः कथयति सु इत्यारभ्य औटष्टकारेणेति शेषः इति सु इति प्रथमः यः प्रत्ययः तत आरभ्य औट् सुवौजस् अम् औट् द्वितीयाविभक्तेः द्विवचनस्य किं नाम वर्तते औट् तस्य टकारेण अत्र सुट् इति प्रत्याहारः गृह्यते इति अर्थः कथयति न तु टाटकारेण कश्चन वदेत् टाभ्यां भिस् इत्यत्र टा इति वर्तते तस्य टकारः यः वर्तते तत्र यावत् स्वीकरोतु औटष्टकारं यावदेव स्वीकृतमिति कुतः टा इत्यस्य टकारं यावत् स्वीकरोतु टा इत्यस्य टकारेण टाटकारेण टा प्रत्ययस्य टकारेण अत्र प्रत्याहारः न परन्तु नाम अयं प्रत्याहारः न सुट् परन्तु सु इति प्रत्ययादारभ्य औट् इति प्रत्ययं यावत् अत्र अयं प्रत्याहारः नाम औट् इति प्रत्ययस्य टकारं यावत् अयं प्रत्याहारः अत्र गृह्यते अतः पञ्च एव प्रत्ययाः अत्र भवन्ति इत्यर्थः समीचीनं कुतः कथयति प्रथमातिक्रमणे कारणाभावात् नाम प्रथमस्य स्वादिषु एकविंशत्यां द्वयोः प्रत्ययोः टकारश्रवणं भवति खलु उभौ अपि इतसंज्ञकौ च टा इत्यत्र विद्यमानः टकारोऽपि इतसंज्ञकः औट् द्वितीयाविभक्तेः द्विवचने विद्यमानः औट् तत्र विद्यमानः टकारोऽपि इतसंज्ञक एव खलु अतः तत्र तस्य टकारेण
नाम प्रथमस्य अतिक्रमणं कृत्वा, प्रथमः कः औटष्टकारः, औटः टकारः, तस्य अतिक्रमणं कृत्वा तृतीयाविभक्तेः वचने विद्यमानः यः टकारः तावत्पर्यन्तं गमने कारणं किमपि नास्ति। नाम तेन साधनीयं किमपि नास्ति, इष्टं किमपि न साधनीयं, प्रत्युत अनिष्टमेव लप्स्यते। अतः प्रकृते टकारेण एव सुट् इति प्रत्याहारः गृह्यते इति भावः। कथयति तदेतदाह, नाम तदिदं सर्वं मनसि कृत्य आह कथयति। किं सूत्रार्थं किं कथयति? स्वादिपञ्चवचनानि इति स्वादिष्व सर्वनामस्थाने स्वादिष्व इति तु अग्रिमं सूत्रमारब्धं। स्वादिपञ्चवचनानि इति मूले पश्यन्तु। स्वादिपञ्चवचनानि नाम सु औ जस् अम् औट् इति पञ्चवचनानि यानि वर्तन्ते, येषामादौ सुः वर्तते, तानि पञ्चवचनानि इमानि सर्वनामस्थानसंज्ञानि स्युरक्लीवस्य। नाम सर्वनामस्थानसंज्ञकानि इमानि भवन्ति अक्लीवस्य, नाम अनपुंसकस्य, नपुंसकरहितस्य। सम्यक्। एवं खलु। तर्हि एतावता दत् अस् इत्यत्र दत् इत्यस्य सर्वनामस्थानसंज्ञा क्षन्तव्यः पदसंज्ञा केन भवितुम् अर्हति तत्सूत्रं यदग्रे पठनीयं, तत्र च सर्वनामस्थानमिति पदं यदा आगमिष्यति तस्य अर्थः अस्माभिः ज्ञातः। सर्वनामस्थानं नाम किम् इति पारिभाषिकं शब्दम् इदं भवति। सर्वनामस्थानसंज्ञा एतस्य भवति। सर्वनामसंज्ञा भिन्ना, सर्वनामस्थानसंज्ञा भिन्ना इत्यत्र मतिः कर्तव्या। संज्ञा विशेषः एषः। समीचीनं। ततः कथयति, ततः अग्रिमं सूत्रम् इदानीं पठ्यते। अपि च यात्रा यतः आरब्धा वर्तते तत्रापि मतिः नूनमेव कर्तव्या। सम्यक्। सूत्रम् अग्रिमं वर्तते। स्वादिष्व सर्वनामस्थाने, सूत्रे द्वे पदे स्तः। स्वादिषु इत्येकं पदं, सप्तमी विभक्तेः एकवचनान्तं तत्पदं भवति। सम्यक्। असर्वनामस्थाने इति द्वितीयं पदं, सप्तमी विभक्तेः एकवचनान्तम् इदं भवति। स्वादिषु इति तु सप्तमी विभक्तेः बहुवचनान्तम्। असर्वनामस्थाने इति च तत्र सप्तमी विभक्तेः एकवचनान्तं भवति। समीचीनं। तर्हि तत्र स्वादिषु इत्यस्य विग्रहः कर्तव्यः। सुः आदिः येषां ते स्वादयः, तेषु स्वादिषु, सप्तमी विभक्ते बहुजनान्तमित्युक्तमेव। असर्वनामस्थाने, न सर्वनामस्थानम् असर्वनामस्थानम्, तस्मिन् असर्वनामस्थाने इत्युच्यते। समीचीनं। न तत्पुरुषसमासो भवति। प्रकृतसूत्रं प्रति पश्यन्तु। प्रथमाध्यायस्य चतुर्थस्य पादस्य 17 सूत्रं वर्तते। सुप्तिङन्तं पदम् इत्यस्मात् सूत्रात् पदम् इत्यनुवर्तते। सुप्तिङन्तं पदं स्वादिष्व सर्वनामस्थाने, तत्र सुप्तिङन्तं पदम् अपि च अन्यानि अपि तत्र सूत्राणि वर्तन्ते खलु। सुप्तिङन्तं पदं नह्येस् इति च स्वादिष्व सर्वनामस्थाने, तदनन्तरं यचिभम्, एवं रीत्या क्रमः वर्तते। अतः सुप्तिङन्तं पदम् इत्यस्मात् सूत्रात् अत्र पदम् इत्यस्य अनुवर्तनं भवति। सम्यक्। ततः अस्य सूत्रार्थः अग्रे वक्ष्यते। सूत्रार्थकथनात् पूर्वम् अपि अत्र अन्यः कश्चन विशेषः वक्तव्यः वर्तते। तञ्च विशेषं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठे तावत् अत्रैव एतावानेव विषयः अस्माभिः पठ्यते। प्रसङ्गस्य मध्ये वयं स्मः। दन्त् इति शब्दस्य दत आदेशे सति शसि परतः अस्माभिः विभिन्नाः विचाराः अत्र आरब्धाः वर्तन्ते।
अतः एतं बुद्धौ स्थापयन्तः अग्रिमपाठाय वयं सज्जाः भवामः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य 47 पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।